विष्णोर्वीर्याणि को वा कथयतु धरणे कश्च रेणून्मिमीते। यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत्। योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियायाम्। त्वद्भक्ता यत्र माद्यन्त्यमृतरसमरन्दश्च यत्र प्रवाहः। आद्याया शेषकर्त्रे प्रतिनिमिषनवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञार्चनादौ। कृष्णाद्यं जन्म यो वा महदिह महतो वर्णयेत्सोऽयमेव प्रीतः पूर्णो यशोभिस्त्वरितमभिसरेत् प्राप्यमन्ते पदं ते। हे स्तोतारः कवीन्द्रास्तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदश्च सारं प्रणुवत जननोपात्तलीलाकथाभिः। जानन्तश्चास्य नामान्यखिलसुखकरानीति सङ्कीर्तयध्वम्। हे विष्णो कीर्तनाद्यैस्तव खलु महतस्तत्त्वबोधं भजेयम्। विष्णो कर्माणि सम्पश्यत मनसि सदा यैः सधर्मानबध्नाद्। यानीन्द्रश्चैष भृत्यप्रियसखयव च व्यातनोत्क्षेमकारी। वीक्षन्ते योगसिद्धा परपदमनिशं यश्च सम्यक् प्रकाशम्। विप्रेन्द्रा जागरूका कृतबहुनुतयो यच्च निर्भासयन्ते। नो जातो जायमानोऽपि च समधिगतस्त्वन्महिम्नोऽवसानम्। देवस्ते यांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो। तं त्वां संस्तौमि नानाविधमिति लोकत्रयस्यापि। ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके। आपसृष्ट्यादिजन्या प्रथममयि भो गर्भदेशे ददु त्वाम्। यत्र त्रय्येव जीवा जलशयन हरे सङ्गता ऐक्यमापन्। तस्याजश्च प्रभो ते विनिहितमभवत् पद्ममेकं हि नाभौ। दिक्पत्रं यत्किलाहुः कनकधरणिवृत्कर्णिकं लोकरूपम्। हे लोका विष्णुरेतद्भुवनमजनयत्तन्न जानेथ यूयम्। युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपम्। निहारप्रख्यमाया परिवृतमनसो मोहितानामरूपैः। प्राणप्रीत्येकतृप्ताश्च रसमखपरा मुकुन्दे। मूर्ध्नामक्ष्णां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वम्। तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि। भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादिषु। आविष्टोऽप्युद्गतत्वादमृतसुकरसं चानुभुङ्क्ते त्वमेव। यत्तु त्रैलोक्यरूपं दधदपि च ततो निर्गतोऽनन्तशुद्ध ज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत्। स्तोकस्ते भाग एवाखिलभुवनतया दृश्यते त्र्यंशकल्पम्। भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते। अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वम्। व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यम्। सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्ते। मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्णरोगात्।